Namaskaram, pranams, a warm welcome to all the participants of Lalita Sahasranama Stotram chanting session, Parayanam. Suswagatam to all the participants. We will start with the Mangalam to the Jagat Guru, and then I have a few instructions to share. And after that, we'll start the chanting of the Sahasranama. Mangalam to the Jagat Gurus. Gurureva gatihi gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh matirasti gurau mama pahi guro. Gurureva gatihi gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroh matirasti gurau mama pahi guro. So before we start today's chanting session, I just want to share a few instructions. Today we will chant the entire Sahasranamam, beginning from the Dhyana Shloka. So I will be starting with the initial verses and then followed by the panelists. Individually, they'll be chanting the verses. And while this happens, I request all the participants, all the attendees to kindly chant, though you are on mute. Please chant the Sahasranama as you have learnt, as you know. This occasion being Navaratri, Dasara, so Devi Lalita Sahasranama Parayanam is a very fortunate thing for all of us to do. We are blessed to get this opportunity to chant. So I request all the attendees to kindly chant along with me, along with the panelists, though you are on mute. So when we reach the last verse, which is pending to be taught, I will teach the last verse, and then I have few other instructions to share, which I will share with you at that point of time. So once again, Swagatam to all. We will start with the Dhyana Shloka. Let us visualize the form of Lalita Parameshwari. Sinduraruna vigrahan trinayanam manikya maulisphurat taranayaka shekharam smitamukhimapi navakshoruham panibhyamalipurnaratnachashakam raktotpalam bibhratim सौम्यां रत्नघटस्थरक्तचरणान् ध्यायेत् परामम्बिकाम्. ॐ श्रीमात्रे नमः. ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला। चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभमृगनाभिविशेषका। वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्ति। भगिनी अग्रिम स्लैड्। ताराकान्ति तिरस्कारिनासाभरणभासुरा कदम्बमञ्जरी क्लृप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुवबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षिदिगन्तरा। निजसल्लाप माधुर्य विनिर्भर्सित कच्छपी मंदस्मित प्रभापूरमज्जत् कामेश मानस। अनाकलित सादृश्य चिबुक श्री विराजिता कामेश बद्ध मांगल्य सूत्र शोभित कंधरा। कनकांगद केयूर कमनीय भुजान्विता रत्नग्रैवेय चिंता कलोल मुक्ता फलान्विता कामेश्वर प्रेम रत्नमणि प्रतिपणस्तनी नाभ्यालवाल रोमाली लता फलकुचद्वयी। लक्ष्य रोमलताधारता समुन्नेय मध्यमा स्तनभारदलन्मध्य पट्टबन्धवलित्रया। अरुणारुण कौसुम्भ वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्य रशनादामभूषिता कामेश ज्ञात सौभाग्यमार्गवोरुद्वयान्विता माणिक्यमुकुटाकार जानुद्वय विराजिता इन्द्रगोपपरीक्षिप्त स्मरतूणाभजङ्घिका गूढगुल्फा कूर्मपृष्ठजयिष्णु प्रपदान्विता नखदीधिति सञ्छन्न नमज्जनतमो गुणा पदद्वय प्रभाजाल पराकृत सरोरुहा। सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा मराली मन्दगमना महालावण्यसेवधिः। Tamam, Ishu. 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 सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था। शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्धुरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढसर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता गिरिचक्ररथारूढदण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्नि प्राकारमध्यगा भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता मन्त्रिण्यम्बा विरचितविषङ्गवधतोषिता विशुक्रप्राणहरणवाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वरा। Aditi. Mahaganesha निर्भिन्न विघ्नयन्त्र प्रहर्षिता भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका। Next. कामेश्वरास्त्र निर्दग्ध सभण्डासुरशून्यका ब्रह्मोपेन्द्र महेन्द्रादिदेव संस्तुत वैभवा हरनेत्राग्नि संदग्ध काम सञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूप मुखपङ्कज कण्ठाधः कटिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यधो भागधारिणी। इषु अस्ति वा? मूलमन्त्रात्मिका मूलकूटत्रयकलेबरा कुलामृतैकरसिका कुलसङ्केतपालिनी। क्षम्यताम्। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तडिल्लता समरुचिषट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी विसतन्तु तनीयसी। भवानी भावना गम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भजापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्दनिभानना शातोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागारागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयघ्नी निर्भावा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। Ma'am, you're on mute. दुष्टदूरा दुराचारशमनी दोषवर्जिता सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया महारूपा महापूज्या महापातकनाशिनी महामाया महासत्त्वा महाशक्तिर्महारतिः महाभोगा महैश्वर्या महावीर्या महाबला महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी महायाग महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्यामहादेवी। नित्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथ चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतसनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यानध्यान। Panchapretasanasina, Panchapretasanasina. Can you chant this verse again? Panchapretasanasina Panchabrahmaswarupini Chinmayi Paramananda Vijnanaghanarupini Dhyanadhyatridhyeya Rupa Dharma Dharma Vivarjita Vishwarupa Jagarini Swapanti Taijasatmika Supta Prajnatmika Turya Sarvavastha Vivarjita Srishtikartri Brahmarupa Goptri Govindarupini Samharini Rudrarupa Tirodhanakarishwari Sadashivanugrahada Panchakrityaparayana Bhanumandala Madhyastha Bhairavi Bhagamalini Padmasana Aditi, I'm not able to hear you. Ishu? Ishu? Can you chant Bhanu Mandala Madhyastha again, Ishu? Yes. Bhanu Mandala Madhyastha Bhairavi Bhagamalini Padmasana Bhagavati Padmanabha Sahodari Unmesha Nimishotpanna Vipanna Bhuvanavali Sahasrashirsha Vadana Sahasrakshi Sahasrapat Abrahmakita Janani Varnashrama Vidhayini Nijajnarupa Nigama Punya Punya Phalaprada Shruti Simanta Sinduri Shruti Simanta Sinduri Krita Padabjadhulika Sakalagama Sandoha Shakti Samputa Mauktika Sakalagama Sandoha Shakti Samputa Mauktika Sakalagama Sandoha Shakti Samputa Mauktika Purushartha Prada Purna Bhogini Bhuvaneshwari Ambika Nadinidhana Hari Brahmendra Sevita Narayani Nadarupa Namarupa Vivarjita Hrinkari Hrimati Hridya Heyopadeya Varjita. Ishu Hrinkari Hrinkari Hrimati. हेमवती हृद्या हेयोपादेयवर्जिता। नारायणी नादरूपा नामरूपविवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणीरस्या रणत्किङ्किणि मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी रहोजागक्रम भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिका तरुणी तापसाराध्या तनुमध्यातमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलभीभूतब्रह्माद्यानन्दसन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ति परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररस सम्पूर्णा जया जालन्धरस्थिता ओड्याणपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडा। षडङ्गदेवतायुक्ता षडङ्गदेवतायुक्ता षड्गुण्यपरिपूरिता नित्यखिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी। Ishu. Prabhavati प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ताव्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शुष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीममहिमा नित्ययौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी शुभ्रूः शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्रादिकायुधोपेता दामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुणान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा। तत्त्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाद्यायुध संपन्ना पीतवर्णातिगर्विता मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। शुक्लसंस्थिता दीर्घ पुनः वदतु। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृकावन्नरूपिणी महाकैलासनिलजा मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमला कोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुः प्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः देवेशी दण्डनीतिस्था। प्रतिपक्षरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता कलात्मिका कलानाथ काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लुप्त ब्रह्माण्डमण्डला अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दावलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजत्कृपा राजपीठनिवेशितनिजाश्रिता राज्यलक्ष्मीः कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलांगी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी। Ishu. चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायण प्रीता नन्दिविद्यानटेश्वरी। Ishu. मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवदावसुधावृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः वोजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्ड भैरवाराध्या मन्त्रिणी न्यस्तराज्यधूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामधुक् कामरूपिणी कलानिधिः काव्यकला रसज्ञा रसशेवधिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परं धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी। जन्म मृत्युजरा तप्त जन विश्रान्तिदायिनी सर्वोपनिषदुद्घुष्टा शान्त्यतीत कलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। Aditi, Kashtha Mahaprana. Can you chant again? कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारण निर्मुक्ता कामकेलितरङ्गिता कनकताटङ्का लीला विग्रहधारिणी अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुधासृतिः संसार पङ्क निर्मग्न समुद्धरण पंडिता यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी धर्माधाराधनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा करुणादित्यपाटला। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा कौलिनी केवलानर्घ्य कैवल्यपददायिनी स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परामोदा मनोमयी व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी पंचमी पंचभूतेशी पंचसंख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बालालीला विनोदिनी सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। धन्यवादाः अमोघ। So Abala Gopavidita onwards I will teach again. The last verse is pending, it is not taught, so I will teach and then Amogha you can repeat after me. Abala Gopavidita. Abala Gopavidita. Abala Gopavidita. सर्वानुल्लङ्घ्य शासना। सर्वानुल्लङ्घ्य शासना। सर्वानुल्लङ्घ्य शासना। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। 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 श्री शिवा। अमोघ। श्री शिवा। श्री शिवा। शिवशक्त्यैक्य। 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 रूपिणी। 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 ललिताम्बिका। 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 श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या। एवं श्रीललिता देव्या। एवं श्रीललिता देव्या। नाम्नां साहस्रकञ्जगुः। नाम्नां साहस्रकञ्जगुः। नाम्नां साहस्रकञ्जगुः। एवं श्रीललिता देव्या नाम्नां साहस्रकञ्जगुः। एवं श्रीललिता देव्या नाम्नां साहस्रकञ्जगुः। एवं श्रीललिता देव्या नाम्नां साहस्रकञ्जगुः। अदिति। श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकञ्जगुः। श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इशु। इशु। Amogha, you can only repeat. Amogha, Shri Shiva. Shri Shiva शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकञ्जगुः। श्री शिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकञ्जगुः। इति श्री ब्रह्माण्डपुराणे उत्तरखण्डे हयग्रीवागस्त्य संवादे श्री ललिता सहस्रनाम स्तोत्र कथनं संपूर्णम्। इति श्री ब्रह्म तदपि उक्तम्। वदतु, कृपया वदतु। इति श्री ब्रह्माण्डपुराणे उत्तरखण्डे हयग्रीवागस्त्य संवादे श्रीललिता सहस्रनामस्तोत्रकथनं सम्पूर्णम्। धन्यवादाः। So thanks to all the panelists. Dhanyavadaha. Today we have learned the last verse of Lalita Sahasranama. So in the next class we will have a scholar who will talk to us on Lalita Mahatmya of Lalita Sahasranama. So the next class, that is 27th, will be our last class for Lalita Sahasranama Stotra Parayanam chanting learning. However, like I said before, the journey doesn't end here. It is a beginning to learn new things and improving ourselves also in the same, learning the same. So next class will be the last class. Please ensure that all of you attend the next class, because we will have a scholar who will be joining us on 27th, who will talk to us, or who will give a small short talk on the importance of Lalita Sahasranama Parayanam. And regarding the evaluation, the assessment, there were a lot of questions. We have received the registrations from all of you. What we will do is we are going through that, and we are trying to work out on a suitable date, probably 2 days and time, because there are a lot of registrations for the assessment. So you will get a communication to your registered email IDs about the slots when you will be having the Parayanam assessment. It will be after November 1st. So most probably it could be on 3rd, November 3rd. However, we will send you a confirmation email with the slots and dates. So please wait for that communication for the assessment. And I'm repeating again, 27th will be our last class, and we will have our one of the scholars, very learned scholar, who has done lot of siddhi in Lalita Sahasranama Parayana. So who will be talking to us about the importance of Lalita Sahasranama Stotram. So please do not miss that class. And there was another request from most of the participants where you wanted an audio or probably a video of the entire Sahasranama chanting, the complete chanting of the Lalita Sahasranama, which we will be doing shortly, and we will be uploading to the course material so that you can access it anytime, and which will also be helpful for your further practice and learning. So with that, we will end the class today. We will complete with the Mangalam. Sarva Mangala Shive Sarvartha Sadhike Sharanye Tryambake Devi Narayani Namostute. Dhanyavadaha. Ram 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 to all the participants. I look forward to see you all in the next class. Dhanyavadaha. Pranams.